श्रीगुरुभ्यो नमः। कक्ष्याम् आरभामहे। योगेन चित्तस्य पदेन वाचा मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। ह्यः अस्माभिः किं चिन्तितम् इति चेत्, यदि अतपरः पक्षः आश्रियते तर्हि तत्र एचैघ्रस्वादेशे इति सूत्रं स्वीकृतं भवति इति तैः दोषः दर्शितः। परन्तु इदं सूत्रं यद् वर्तते तत् केवलम् अतपरपक्षे तावदेव न, तपरपक्षे अपि अपेक्षितं भवति इति प्रतिपादितं। तस्य पुनः तपरवादिना प्रत्याख्यानमपि कृतम् एचश्च उत्तरभूयस्त्वादिति वार्तिकमादाय। तथैव अतपरवादिनापि तर्हि अस्माकं पक्षेऽपि तद् नापेक्षितं प्रत्याख्यातुं शक्यते इति सिद्धमेघः स्थानत्वात् इति वार्तिकमादाय पक्षद्वयेऽपि अर्थात् तपर अतपर इति पक्षद्वयेऽपि एचैघ्रस्वादेशे इति यत् सूत्रं तस्य प्रत्याख्यानं कृतं वर्तते। एतावता एतावान् विचारः यः कृतः वर्तते एतावत् अवगतं खलु? आम् आचार्ये, नमस्कारः आचार्ये। तर्हि अग्रे गन्तुं शक्नुमः। दृश्यते खलु? आम् आचार्य, दृश्यते। आक्षेपभाष्यं ननु च एङः संस्थानतरौ अर्ध एकार अर्ध ओकारः। आक्षेपः क्रियते इतः परं। कः आक्षेपः इति चेत् ये एङ् वर्णाः सन्ति तेषां स्थानसाम्यतः यदि स्थानसाम्यं द्रष्टव्यं तर्हि समानं स्थानं वर्तते अर्ध एकारस्य अर्ध ओकारस्य च। तर्हि एङः सस्थानत्वम् अर्ध एकार अर्ध ओकारस्य वर्तते खलु? समानं स्थानं कस्य वर्तते? अर्धमात्रिकः यः एकारः पुनश्च अर्धमात्रिकः यः ओकारः तयोः वर्तते। तर्हि तस्यैव उपदेशं कुर्मः। ननु च एङः सस्थानौ अर्ध एकार अर्ध ओकारः। एङ् वर्णानां स्थानसाम्यात् यदि पश्यामः तर्हि ह्रस्वे कर्तव्ये कः आदेशः स्यात् इत्युक्ते समानस्थानत्वात् अर्ध एकारः अर्ध ओकारः एव स्यात् खलु इति आक्षेपः। अवगतम्? आम् आचार्य। अतः तत्प्रति समाधानत्वेन समाधानभाष्यम् अग्रे पठ्यते। न तौ स्तः। कौ अर्ध एकारः पुनश्च अर्ध ओकारः। अर्ध एकार ओकारौ न स्तः। यदि तौ स्तः तर्हि खलु तयोः उपदेशः कर्तव्यः इति भवति। आक्षेपः कः क्रियते इत्युक्ते अर्ध एकारः अर्धोकारः वर्तते इति कृत्वा तस्यैव उपदेशं कुर्मः। अर्ध एकार अर्ध ओकारेणैव दीर्घ एकारस्य दीर्घ ओकारस्यापि ग्रहणं भवितुमर्हति तदा। एवं सम्यक् वा? अतः किं वदन्ति इदानीम् इत्युक्ते नास्ति अर्ध एकार ओकारो नैव स्तः। यदि अर्ध एकारः अर्ध ओकारः एव स्यात् तर्हि तस्यैव उपदेशः कुर्यात्। किमर्थम् इति चेत् अर्ध एकार अर्ध ओकारयोः उपदेशे लाघवमस्ति। पुनश्च ताभ्यामेव दीर्घप्रत्ययोरपि ग्रहणं सिद्ध्यति स्म, परन्तु तत्तु न कृतं। तर्हि किं तेन ज्ञायते इत्युक्ते अर्ध एकारः अर्ध ओकारः न स्तः इति ज्ञायते। अतः वदन्ति न तौ स्तः। यदि हि तौ स्यातां तावेव अयमुपदिशेत्। सम्यक्? प्रतिपकारः तदेव वदति तावेव इति ताभ्याम् उपदिष्टाभ्यां दीर्घप्रत्ययोरपि ग्रहणं सिद्ध्यति इति भावः। ताभ्याम् इत्युक्ते अर्ध एकार अर्ध ओकाराभ्याम् उपदिष्टाभ्यां ताभ्यां किं सिद्ध्यति? दीर्घप्रत्ययोरपि ग्रहणं सिद्ध्यति इत्यर्थः। तर्हि लाघवं वर्तते अर्धमात्रिकयोः उपदेशे, तर्हि तदेव कुर्यात् यदि तयोः सत्त्वं वर्तते तर्हि इत्यर्थः।
सम्यक् अग्रे उच्यते तत्र गुणसंज्ञा अदेङ्गुणः इत्यनेन सूत्रेण गुणसंज्ञा विधीयते। पश्यन्तु अदेङ्गुणः इत्यत्र यदि एकमात्रिकस्य एकारस्य एकमात्रिकस्य ओकारस्य ग्रहणं स्यात् तर्हि क्वचित् दोषः भवति। अतः तत्र तु किं कर्तव्यम् इत्युक्ते अदेङ्गुणः इत्यत्र तु द्विमात्रिकः यः एकारः पुनश्च द्विमात्रिकः यः ओकारः तस्यैव पाठः कर्तव्यः। अन्यथा यदि अर्धमात्रिकौ स्यातां तर्हि तयोरेव इदानीं निर्देशः अत्र भवेत्। कुत्र अदेङ्गुणः इत्यत्रापि सम्यक् वा। तत्रापि अदेङ्गुणः इत्यत्रापि यदि अर्धमात्रिकस्य सत्वं तर्हि अदेङ्गुणः इत्यत्रापि अर्धमात्रिक एकार ओकारयोः ग्रहणं स्यात् अर्थात् निर्देशः स्यात्। परन्तु तत्तु न कृतं खलु। किमर्थम् इति चेत् एकारस्य स्थाने यदि अर्धमात्रिकस्य आदेशः तर्हि एकारस्य स्थाने इकारः स्यात्, परन्तु तद् न इष्टमिति कृत्वा अत्र दीर्घयोः एव ग्रहणं क्रियते इत्यर्थः। अवगतम्? आम् अवगतम्। अतः अत्र किं कर्तव्यम् इति चेत् यदि अर्धमात्रिकयोः एकार ओकारयोः सत्वम् इति भवद्भिः उच्यते तर्हि दीर्घ एकारस्य पुनश्च दीर्घ ओकारस्य पाठः न कर्तव्यः आसीत्। ह्रस्व क्षम्यतां मया दीर्घ इति पदप्रयोगः कृतः वर्तते। यदि ह्रस्व एकारस्य पुनश्च ह्रस्व ओकारस्य ह्रस्व इत्यनेन सूत्रेण अर्ध इति अर्धमात्रिकः इति विवक्षामः। अर्थात् मात्राद्वयम् एकारस्य, परन्तु तस्य यदि ह्रस्वः तर्हि एकमात्रिकः एकारः। तर्हि तादृशस्य एकमात्रिकस्य एकारस्य यदि तत्र सत्त्वमस्ति अर्थात् सः यदि विद्यते तर्हि तस्यैव उपदेशः लाघवेन कुर्यात्। सम्यक् वा। तत्र समाधानमपि पठितं नास्ति अर्धेकारः अर्ध ओकारः नास्ति एव इति। तदुपरि पुनः आक्षेपः क्रियते। हा अस्तु, अग्रे पङ्क्तिं पठन्ति वा? कुतः ननु च इत्यतः वा? हा ननु च भोः। ननु च ननु च भोः छन्दोगानां सात्यं उग्रिराणायन उग्रिराय किमस्ति पुरिराणायनीयाः। उग्रिराणायनीयाः अर्धमोकारं च धीयते सुजाते किमस्ति एष्वसुनृते। एष्वसु एष्वसूनृते अध्वर्यो ओद्भिः सुतं शुक्रं ते एन्यद्यजतं ते एन्यत् इति। पश्यन्तु तत्र छन्दोगाः सन्ति केचन सात्यमुग्रिराणायनीयाः इति। तत्र शाखाः भवन्ति खलु वेदे। तत्र सात्यमुग्रिराणायनीयाः इति एकं मतम् इत्युक्ते किम् एकः समुदायः। ते किं कुर्वन्ति इत्युक्ते तत्र पठनकाले वेदस्य यदा पठनं तैः क्रियते तदा सुजाते एष्वसु नृते इत्यादिषु तत्र एकारः वर्तते। पश्यन्तु तस्य एकारस्य अधः किञ्चित् चिह्नं दत्तमस्ति। एवमेव अध्वर्यो ओद्रिभिः ओद्रिभिः सुतम् इत्यत्र ओकारस्य अधः किञ्चित् चिह्नं दत्तं। तर्हि अत्र ये एकार ओकारादयः सन्ति तद् तैः तेषां किं क्रियते इत्युक्ते अर्ध एकार अर्ध ओकारस्य उच्चारणं तैः क्रियते, तत्र पठनं क्रियते। कैः सात्यमुग्रिराणायनीयाः इति ये सन्ति ते अर्धमेकारम् अर्ध ओकारं च पठन्ति। दर्शितमस्ति उदाहरणमत्र तत्र। तर्हि अर्ध एकार ओकारौ पठितौ तैः इति कृत्वा तयोः सत्वं वर्तते इदानीं। सम्यक् वा। तर्हि तौ स्तः इति कृत्वा तयोरेव उपदेशः स्यात्। पुनश्च तत्र प्रकृत्यान्तः पादमव्यपरे इति एकं सूत्रमस्ति, ज्ञायते वा? तत्र प्रकृत्यान्तः पादमव्यपरे इत्यनेन सूत्रेण अकारस्य अर्धमेकारं पुनश्च अर्धम् ओकारं पठन्ति। किमर्थम् इति प्रकृतिभावं विधानाय।
तर्हि इदानीम् अर्ध एकारः अर्ध ओकारौ स्तः इति जातम् इति तपरवादिनः आशयः। अवगतं वा? ननु च भोः आम् छन्दोगानां सात्यमुग्रिराणायनीयाः। हा, किमपि प्रष्टव्यं वा? न न अवगतमिति। हम्म, अस्तु पङ्क्तिं पठामि एकवारं। ननु च भोः छन्दोगानां सात्यमुग्रिराणायनीयाः अर्धमेकारम् अर्धमोकारं च अधीयते। सुजाते एष्वसूनृते अध्वर्यो ओदृभिः सुतं शुक्रं ते एन्यद् यजतं ते एन्यत् इति तत्र उदाहरणमपि तैः दर्शितं। तर्हि अत्र सर्वत्रापि तैः किं क्रियते? अर्ध एकारस्य क्षम्यतां, हा, अर्ध एकारस्य अर्ध ओकारस्य पाठः क्रियते इति कृत्वा किं कर्तव्यं? नाम तयोः सत्त्वं ज्ञापितं तेन। तर्हि तौ स्तः इति कृत्वा तस्य तयोः एव उपदेशः स्यात् खलु इत्याशयः। प्रतिपकारः तदेव वदति, अन्तःपादस्थस्य अव्यपरस्य अकारस्य अर्धमेकारम् अर्धमोकारं च विदधति। किमर्थम् इति चेत् प्रकृतिभावविधानार्थम्। सम्यक्? अत्र अर्ध एकारम् अर्ध ओकारम् अस्ति इति कथं ज्ञायते? यत्र तेषां सुजाते एषु व्याख्यानेनैव, अर्थात् तैः यदा पारायणं क्रियते तदा तैः तद् ह्रस्वत्वेन उच्चार्यते। अस्तु एवम्। अस्तु, अतः तेन ज्ञातव्यं भवति तत्। अतः तत्र इतः परम् अग्रे समाधानं पठ्यते। हा, पठन्ति वा? समाधानपङ्क्तिं पठन्ति वा? पार्षदकृतिरेषा तत्र भवताम्। हम्म, नैव नैव हि लोके न अन्यस्मिन् वेदे अर्ध एकारो अर्ध ओकारो अस्ति। हम्म। भवान् इदानीं यद् वदनस्ति तद् पार्षद्कृतिः इति उच्यते। पार्षद् इत्यस्य परिषत् इति पदं श्रुतं स्यात्। परिषत् इत्यनेन किम् उच्यते इति ज्ञायते वा? परिषत् इत्यपि उच्यते, पर्षद् इत्यपि उच्यते। परिषत् इत्युक्ते शास्त्र विशेषाध्ययनं यैः क्रियते खलु तेषाम् एकः समूहः। सम्यक् वा? तस्य कृते परिषत् इति उच्यते, अथवा तु पर्षद् इति वा उच्यते। तर्हि पर्षत् तत्र भवा काचित् कृतिः पार्षद् कृतिः इति उच्यते। अर्थात् तेषां भवतां यत् यत् परिषद् वर्तते, भवतां यः समुदायः, तत् समुदाये केवलं तथा पाठः क्रियते, न तु अन्यत्र। तदपि गीतिवशात् तथा उच्चारणं तत्र भवद्भिः क्रियते। वस्तुतः तत्र किं नास्ति? अन्येषां मते अर्ध एकारः उत अर्ध ओकारः नास्ति। भवद्भिः गीतिवशात् तथा उच्चारणं तत्र क्रियते भवतां समुदाये केवलम्। अतः पार्षत्कृतिरेषा तत्र भवताम्। नैव हि लोके न अन्यस्मिन् वेदे अर्ध एकारः अर्ध ओकारः अस्ति। भवतां पक्षे केवलं, भवतां मते केवलं तथा वर्तते। तद्भिन्न मते कुत्रापि किं नास्ति? अर्ध एकारः उत अर्ध ओकारः नास्ति इत्यर्थः। अत्र पार्षदकृतिरेषा अथवा पार्षद्कृतिरेषा इति वा? अत्र फलम् पार्षदकृति इति न, वस्तुतः पार्षत्कृतिरिति भवेत्। एवम् अस्तु। अग्रे प्रतिपकारः अपि तस्यैव तदेव वदति, पार्षदकृतिरिति। अत्रापि पार्षदकृति इति पदम् उद्धृतं, परन्तु अकृति इति न भवेत्, कृतिः इत्येव खलु भवेत्। अस्तु, अहं तदेकवारं विचिन्त्य वदामि तत्र किं पदमस्ति इति। अस्तु, अकृतिः इति वस्तुतः न युज्यते तत्र, कृतिः इत्येव वक्तव्यम्। अस्तु गीतिवशात् तथा उच्चारणम् इत्यर्थः। भवद्भिः तद् किं क्रियते?
इत्युक्ते वेदकथनवेलायां नीतिवशात् तथा उच्चारणम् अर्ध एकारवदुच्चारणं क्रियते, परन्तु वस्तुतः तथा नास्ति इत्यर्थः। एतावत् स्पष्टम्? गीति इत्युक्ते कथनं वेदपारायणादिकं सर्वं क्रियते आ, खलु, अस्तु अस्तु। तत् इत्यर्थः। अग्रे अग्रिमं पठन्ति वा? पश्यतु तर्हि एवम् इदानीं किं जातम् इत्युक्ते एकः दोषः दर्शितः, एते ह्रस्वादेशे इति सूत्रं स्वीकृतं भवति इति। सम्यक् वा? इतः परम् अग्रे पुनः इतोपि अतपरः पक्षः दूषणीयः इति कृत्वा द्वितीयं वार्तिकम् आरभ्यते, एकादेशे दीर्घग्रहणम् इति। एकादेशे दीर्घग्रहणं कर्तव्यम्। आद्गुणः दीर्घः वृद्धिरेचि दीर्घः इति। किं प्रयोजनम्? आन्तर्यत आन्तर्यत किम् आन्तर्यतः आन्त आन्तर्यतः त्रिमात्रचतुर्मात्राणां हम्म स्थानिनां चतुर्मात्रा मा भुवन्निति। हम्म खट्वा इन्द्रः खट्वेन्द्रः, खट्वा उदकं खट्वोदकं, खट्वा ईशा खट्वेषा, खट्वा ऊढा खट्वोढा, खट्वा एलका खट्वैलका, खट्वा ओदनः खट्वौदनः, खट्वा ऐतिकायनः खट्वैतिकायनः, खट्वा औपगवः खट्वौपगवः इति। पश्यन्तु, यदि इदानीम् अतपराणि सन्ध्यक्षराणि अक्षराणि पठ्यन्ते तर्हि कश्चन द्वितीयः अपि दोषः भवति इति उच्यते। यत्र एकादेशः विधीयते पूर्वपरयोः स्थाने, एकादेशः यत्र विधीयते तत्र दीर्घग्रहणं कर्तव्यं भवति इति दोषः। किमर्थम् इति चेत् आद्गुणः इति एकं सूत्रमस्ति। आद्गुणः इत्यनेन सूत्रेण किमुच्यते? गुण एकादेशः, पूर्वपरयोः स्थाने गुणः एकादेशः विधीयते इति उच्यते। सम्यक् वा? हा, इदानीं पश्यन्तु, खट्वा इन्द्रः इति उदाहरणमस्ति। खट्वा इन्द्रः इति स्थिते आकारस्य कति मात्राः? द्विमात्रिका। द्विमात्रा। आकारः द्विमात्रिकः, इकारस्य एकमात्रा। आम्। एवं वा? आकार इकारयोः स्थाने खलु गुणः एकादेशः क्रियते, तदा खलु खट्वेन्द्रः इति रूपं सिद्ध्यति। आम्। एवं। तर्हि आकारस्य द्विमात्रा, इकारस्य एका मात्रा, एतयोः मेलनेन त्रिमात्रा सिद्धा इदानीम् आहत्य। आम्। तर्हि स्थानिनः त्रिमात्रिकत्वात् आदिश्यमानः यः गुणवर्णः सः अपि इदानीं त्रिमात्रिकः स्यात्। आम्। आम् आचार्य। सम्यक्? हम्म। अतः किं कर्तव्यं? तद् मा भूत् इति कृत्वा किं कर्तव्यं? तत्र सूत्रे आद्गुणः दीर्घः इति वक्तव्यं। यद्यपि स्थानी त्रिमात्रिकः, तथापि आदिश्यमानः यः एकारः सः तु दीर्घः एव, द्विमात्रिकः एव आदिश्यते इत्यर्थः। स्पष्टम्? आम्, आम् स्पष्टम्। आचार्य। एतत् भाष्यस्य वचनमस्ति वा आचार्य? अत्र आक्षेपः आक्षेपः न आक्षेप भाष्यकाराणाम् आशयः अयम्। अस्तु। तत्र बहूनि उदाहरणानि दत्तानि सन्ति तावदेव, विशेषः कोऽपि नास्ति। पश्यन्तु, एकवारम् अहं पङ्क्तिं पठामि। एकादेशे दीर्घग्रहणं कर्तव्यम्, आद्गुणः दीर्घः वृद्धिरेचि दीर्घः इति। एवं यत्र गुणः एकादेशः विद्यते तत्रापि दीर्घग्रहणं कर्तव्यं, यत्र एकादेशः विद्यते तत्रापि दीर्घग्रहणं कर्तव्यम् इत्यर्थः। तर्हि इदानीं गुणस्य पुनश्च वृद्धेः उदाहरणानि दर्श्यन्ते। आन्तर्यतः त्रिमात्रचतुर्मात्राणां स्थानिनां त्रिमात्रचतुर्मात्राः मा भूवन् इति। सम्यक् वा? स्थानिनः सदृशः एव खलु आदेशः विधीयते। तर्हि यत्र इदानीं गुणः वा वृद्धिर्वा विधीयते तत्र स्थानिनः यावत्यः मात्राः तन्मात्रिकः आदेशः स्यात्। परन्तु तद्माभूत् इति कृत्वा किं कर्तव्यं? सूत्रे दीर्घग्रहणं कर्तव्यम् इत्यर्थः। तत्र उदाहरणं दर्शयन्ति, खट्वा इन्द्रः खट्वेन्द्रः गुणस्य उदाहरणमिदं। खट्वा उदकं खट्वोदकम् इदमपि गुणस्य उदाहरणं। खट्वा ईशा खट्वेषा इदमपि गुणस्य उदाहरणं, परन्तु अत्र आकारस्यापि द्विमात्रा, ईकारस्यापि मात्राद्वयमिति आहत्य मात्राचतुष्टयम्।
तर्हि आदेशोऽपि चतुर्मात्रिकः स्यात्, अतः तन्माभूत् इति कृत्वा दीर्घग्रहणं कर्तव्यम् इत्यर्थः। एवमेव खट्वा ऊढा खट्वोढा इति इदमपि गुणस्य उदाहरणं। खट्वा एलका खट्वैलका इतीदं वृद्धेः उदाहरणं। खट्वा ओदनः खट्वौदनः, खट्वा ऐतिकायनः खट्वैतिकायनः, खट्वा औपगवः खट्वोपगवः इति केवलम् उदाहरणानि दर्शितानि सन्ति, अत्र कोऽपि विशेषः नास्ति। स्पष्टमस्ति? आम् स्पष्टं। खट्वा आम् इत्युक्ते आचार्य। किम्? हा, किं खट्वा इत्युक्ते खट्वा इत्युक्ते किम्? अस्माकं भाषायां किं पर्यङ्कः वा आचार्य? उच्यते? पर्यङ्कः न? हा, एवम् एवं पर्यङ्कः इत्यर्थः। एवम् अस्तु। मञ्च सदृशः भवति खलु, तदित्यर्थः। अस्तु वा? आम् प्रतिपकारः वदति आन्तर्यतः इति, अन्यस्य असम्भवात् इदमत्र नास्ति। हा, पश्यन्तु, इदानीं तैः किमुक्तम् इत्युक्ते आन्तर्यतः त्रिमात्रचतुर्मात्राणां स्थानिनां त्रिमात्रचतुर्मात्राः आदेशाः स्युः इति खलु। यदि स्थाने एकमात्रिकः तर्हि आदेशोऽपि एकमात्रिकः एव भवति, सत्यं खलु? यदि स्थानी एकमात्रिकः तर्हि आदेशः अपि किं स्यात्? एकमात्रिकः स्यात्। यदि स्थानी प्लुतः तर्हि आदेशोऽपि आदेशः प्लुतः। प्लुतः स्यात्। यदि स्थानी प्लुतः तर्हि आदेशोऽपि प्लुतः एव आदिश्यते। अतः अत्र पश्यन्तु, एकः पूर्वमपि प्रायः अस्माभिः पठितमिति इति अहं चिन्तयामि। प्लुतश्च विषये स्मृतः इति एकः नियमः अस्ति, पठितः खलु अस्माभिः, पूर्वत्र सूत्रे आगतम्, यदि स्मर्यते। न प्लुतः स्मर्य। प्लुतः तस्य विषयः यः वर्तते तद्विषये केवलं प्रवर्तते इति उक्तम्। दूरात् धूते इत्यादि प्लुतस्य यः विषयः तद्विषये केवलं प्लुतः विधीयते इति प्लुतश्च विषये स्मृतः इत्यस्य अर्थः। परन्तु अत्र प्रकृते प्लुतश्च विषये स्मृतः इति यद् किं यः नियमः, सः नियमः प्रकृते न प्रवर्तते। किमर्थम् इति चेत् यदि स्थाने प्लुतः तर्हि आदेशस्यापि अवश्यं स्थानिनः सदृशत्वात् आन्तर्यतः अस्माभिः तत्र विचारः क्रियते इति कृत्वा स्थानिनः नाम स्थाने यदि प्लुतः तर्हि तस्य स्थाने आदेशोऽपि प्लुतः एव भवति। अतः अत्र प्लुतश्च विषये स्मृतः इति यः नियमः सः अत्र नान्वेति इत्यर्थः। प्रतिपकारः तदेव वदति आन्तर्यतः इति, अन्यस्य असम्भवात् इदमत्र नास्ति। किं नास्ति? विषये स्मृतः इति नास्ति इत्यर्थः। किमर्थम् इति चेत् स्थाने प्लुतः इति कृत्वा तस्य स्थाने अन्यस्य आदेशः भवितुमेव नार्हति तत्। आम् स्पष्टम्। आम् आचार्य। अस्तु, एतावत् भवतु अद्य। आचार्य अत्र एका अग्रिमं शङ्का अस्ति। हा अत्र शङ्का एवमस्ति यत् तत्र आद्गुण तथा च वृद्धिरेचि इति सूत्रम् अहं चिन्तयामि पूर्वपरयोः इति अधिकारे आयाति, सम्यक् वा? सत्यं सत्यं। हा, तर्हि अत्र केवलं मात्राद्वयमेव भवति, चतुष्टयं तु न भवति, यतोहि पूर्वपरयोः इत्यस्य अधिकारः अस्ति अत्र। तर्हि चतुष्टयं मात्रा कथं सत्यं भवति? पूर्वपरयोः, पश्यन्तु, पूर्वपरयोः खलु स्थाने एकादेशः, आम् न तु कस्यचित् हम्म, एकस्य स्थाने। आम् आम् तर्हि इदानीं खट्वा ईशा इति वर्तते। हम्म, पूर्वः यः आकारः, परः यः ईकारः, तयोः स्थाने गुणः एकादेशः। आम् एवं तर्हि आकारस्य द्विमात्रा ईकारस्य द्विमात्रा जातं खलु मात्रा चतुष्टयम्। आम् जातं, किन्तु तयोः अधिकारः स्थाने तु खलु एकादेशः कर्तव्यः। आम् आम् हा, आम्, किन्तु एतत्तु पूर्वपरयोः अधिकारे, तर्हि
एकस्य एव मात्राग्रहणं भवति खलु, द्वयोः न भवति इति मम न न आशयः। न न कथम् एकस्यैव पूर्वपरयोः इत्यधिकारः इति कृत्वा एव उभयोः मात्राग्रहणं भवति। उभयोः मात्राग्रहणम् इत्युक्ते पश्यन्तु, केवलस्य आकारस्य स्थाने तावदेव न आदेशः खलु, अथवा आम् तु केवलस्य ईकारस्य स्थाने एव न आदेशः खलु। आम् आम् उभयोः स्थाने खलु एकः आदिश्यते। तर्हि किन्तु इदानीं स्थानीत्वेन कयोः ग्रहणम्? आम् स्थानीत्वेन किन्तु किं गृह्यते तर्हि इदानीं? न आम् केवलः सत्यम्। आकारः स्थानी, अथवा तु न केवलः ईकारः स्थानी, अपि तु आकार ईकार द्वयमपि स्थानीत्वेन उभयोः ग्रहणम्। आम् सत्यं। तर्हि उभयोः आम् मिलित्वा कति मात्राः इदानीं भवन्ति? आकार ईकारयोः चतुष्टयं मात्रा चतुष्टयं खलु। तर्हि चतुष्टयं स्थानिनः भवति। मात्रा चतुष्टयं। तर्हि तथा स्थानिसदृशः आदेशः भवति इत्युक्तत्वात् आदेशोऽपि चतुर्मात्रिकः स्यात्। आम् हा, आचार्य। पृच्छन्तु पृच्छन्तु, अवगतं वा? किन्तु आम् अवगतं, किन्तु पूर्वपरयोः स्थाने एकः इति उक्तमस्ति खलु। सत्यं, पूर्वपरयोः स्थाने एकः आदेशः एकः इति अन्वयः। हा, तर्हि एकः अर्थात् आदेशः एकः भवति। हा, एकः, तर्हि कस्यपि एकस्य मात्रयोः एव ग्रहणं न भवति वा इति मम शङ्का। न पश्यन्तु, प्रायः हम्म, भवतीभिः एवं तत्र गृह्यमाणमस्ति, हम्म, एकः इत्यस्य अन्वयः स्थानिनि न कर्तव्यः वर्तते। हा, हम्म, पूर्वपरयोः एकः इति भवतीभिः एकः इत्यस्य स्थानिनि अन्वयः क्रियमाणः वर्तते, स्थानिनि अन्वयः न कर्तव्यः वर्तते। पूर्वपरयोः स्थाने यः आदेशः सः एकः भवति इति उच्यते। अस्तु अस्तु, आदेशेन तस्य अन्वयः भवति, न तु स्थानिना। एवं, स्थानिना न तु स्थानिनि तस्य अन्वयः स्थानिना नास्ति। हा, स्थानिना सह हा, तद् न अन्वयति। अस्तु। तर्हि हम्म, स्थानित्वेन तु इदानीम् उभयोः ग्रहणं, पूर्वस्य परस्य च। अस्तु अस्तु आचार्य, अवगतम्। स्पष्टं? हा, आम् तर्हि आचार्य, अद्य अत्र धन्यवादः। समापयामः, अग्रिमं श्वः अनुवर्तयामः। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरमुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। धन्यवादः आचार्य, नमस्कारः आचार्य। धन्यवादः।